श्रीबालाभुजङ्गस्तोत्रम्। श्रीनीललोहित उवाच जगद्धोनिरूपां सुवेशीं च रक्तां गुणातीतसंज्ञां महागुह्यगुह्यां महासर्पभूषां भवेशादिपूज्यां महात्युग्रबालां भजेहिं हि नित्यां महास्वर्णवर्णां शिवपृष्ठसंस्थां महामुण्डमालां गले शोभमानां महाचर्मवस्त्रां महाशङ्खहस्तां महात्युग्रबालां भजेहिं हि नित्यं सदा सुप्रसन्नां भृता सूक्ष्मसूक्ष्मां वराभीतिहस्तां धृता वाक्षपुस्तां महाकिन्नरेशीं भगाकारविद्यां महात्युग्रबालां भजेऽहं हि नित्यां तिनीं तीकिनीनां रवां किङ्किनीनां हहाहा महालापशब्दां ततैतै महानृत्यां महात्युग्रबालां भजेऽहं हि नित्यां ननानारिरीरी महागीशशम्भु हुहुवु पशो रक्तपानां दिमिन्धिं मृदङ्गस्य शब्दां महात्युग्रबालां भजेऽहं हि नित्यां महाचक्रसंस्थां त्रिमात्रा स्वरूपां शिवार्धाङ्गभूतां महापुष्पमालां महादुःखहर्त्रीं महाप्रेतसंस्थां महात्युग्रबालां भजेऽहं हि नित्यां स्फुरत्पद्मवक्त्रां हिमांशोकलापां महाकोमलाङ्गी सुरेशेन मान्यां जगत्पालनैकाग्रचित्तां सुपुष्टां महात्युग्रबालां भजेऽहं हि नित्यां महादैत्यनाशीं सुरानित्यपालीं महाबुद्धिराशीं कवीनां मुखस्थां जटीनां ह्यधिस्थां मनूनां शिरस्तां महात्युग्रबालां भजेऽहं हि नित्यां भुजङ्गाख्यं महास्तोत्रं त्रिषु लोकेषु दुर्लभं महासिद्धिप्रदं दिव्यं चतुर्वर्गफलप्रदं सर्वक्रतुफलं भद्रे सर्वव्रतफलं तथा सर्वदानोद्भवं पुण्यं लभते नात्र संशयः विवादे कलहे घोरे महादुःखे पराजये ग्रहदोषे महारोगे पठे स्तोत्रं विचक्षणः सर्वदोषाः विनश्यन्ति लभते वाञ्छितं फलम् दूतीयागे पठेद्देवी सर्वशत्रुक्षयो भवेत् महाचक्रे पठेद्देवी लभते परमं पदं पूजान्ते पठते भक्त्या महाबलिफलप्रदं पितृगेहे तुर्यपते शून्यागारे शिवालये बिल्वमूले चैकवृक्षे रतो मधुसमागमे पठेत् स्तोत्रं महेशानि जीवन्मुक्तः स उच्यते त्रिकालं पठते नित्यं देवी पुत्रत्वमाप्नुयात् इति श्रीकालानलतन्त्रे श्रीबालभुजङ्गस्तोत्रम्।